अथ काशी विश्वेश्वरादिस्तोत्रम्। नमः श्रीविश्वनाथाय देववन्द्यपदायते। काशीशेषावतारे मे देवदेव ह्युपादिश। मायाधीशं महात्मानं सर्वकारणकारणं वन्दे तं माधवं देवं यः काशीं चाधितिष्ठति। वन्दे तं धर्मगोप्तारं सर्वगुह्यार्थवेदिनं गणदेवं ढुण्ढिराजं तं महान्तं स्वविघ्नहं। भारं वोढुं स्वभक्तानां यो योगं प्राप्त उत्तमं तं स ढुण्ढिं दण्डपाणिं वन्दे गङ्गातटस्थितं। भैरवं दंष्ट्राकरालं भक्ताभयकरं भजे। दुष्टदण्डशूलशीर्षधरं वामाध्वचारिणं श्रीकाशीं पापशमनिं दमनिं दुष्टचेतसः। स्वनिःश्रेणीं चाविमुक्तपुरीं मर्त्यहितां भजे। नमामि चतुराराध्यां सदानिन्मे।